भगवत गीता षष्ठोऽध्याय ध्यानयोगा। श्री भगवानुवाच प्रशान्ता मनसां येनां योगिनां सुखमुत्तमम् उपैति शान्तरजसां ब्रह्मभूतामकल्मषां युञ्जन्नीवां सदात्मानं योगी विगता कल्मषा सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमाश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समादर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समां पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच यो अयं योगस्तया प्रोक्ता साम्येन मधुसूदन एतस्वाहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलां हि मना कृष्ण प्रमाथि बलवदृढां तस्याहं निग्रहं मन्ये वायोरिवासु दुष्करां। श्री भगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलाम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगं दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः। अर्जुन उवाच आयति श्रद्धयोपेतो योगाश्चलिता मानसा अप्राप्य योगा संसिद्धिं काम गतिं कृष्ण गच्छति कश्चिन्नो भया विभ्रष्ट छिन्ना भ्रमीव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मण पथि एतन्मे संशयं कृष्ण छेत्तुमर्हस्यशेषतः त्वादन्य संशयास्य चित्ता न उपपद्यते। श्री भगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोका नोषित्वा शाश्वती समा शुचिनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्विदुर्लभतरं लोके जन्म यादृशां
तत्रातां बुद्धि समयोगां लभते पूर्वदेहिकां यतते च ततो भूया साम सिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते अवशोऽपि सा जिज्ञासुरसि योगस्य शब्द ब्रह्माति वर्तते प्रायत्नात् यतमानस्तु योगी संशुद्धा किल्बिषः अनेका जन्म संसिद्धा स्ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजति यो मां मे युक्ता तमो मतः ओम तत्सत् इति ध्यानयोगा नाम षष्ठोऽध्याय सम्पूर्णम्। श्री श्री गीता माहात्म्यं सूत उवाच महात्म्यमेतद्गीताया कृष्णा प्रोक्तां पुरातनां गीतान्ते पठते यस्तु यतोक्ता फलभाग् भवेत् गीताया पठनं कृत्वा महात्म्यं नैवाया पठेत् वृथा पाठफलं तस्य श्रम एव उदाहृतः एतान् महात्मा संयुक्तं गीता पाठं करोति या श्रद्धया या शृणोत्येव परमां गतिमाप्नुयात् श्रुत्वा गीतामर्थयुक्तं महात्मां या शृणोति च तस्या पुण्यफलं लोके भवेत् सर्वसुखावहम्। ओम श्री परमात्मने नमः। ओम